स्वप्नः साकारतां गतः। बाल्ये एव मातापितृवियोगं प्राप्तवान् सुरेशः पितामहेन पोष्यमाणः सन् तारुण्यं प्राप्तवान्। पितामहः तं महता प्रेम्णा पालितवान् आसीत् इत्यतः 18 अपि वयसि सः गृहस्य कष्टसुखादिकम् उत्तरदायित्वं वा न जानाति स्म। अथ कदाचित् तदीयः पितामहः रोगग्रस्तः जातः। तस्य चिकित्सार्थं गृहे धनं किञ्चिदपि न आसीत्। इदानीं किं करणीयम् इति समस्या उत्पन्ना सुरेशस्य पुरतः। गृहविक्रयणात् ऋते अन्यः कोऽपि मार्गः नास्ति इति निर्णीतवान् सुरेशः। सुरेशस्य आशयं ज्ञात्वा पितामहः उक्तवान्, वत्स, जीर्णकायस्य मम निमित्तं गृहं विक्रीयते चेत् अग्रे भवान् आश्रयहीनः भवेत्, जीवनं दुस्सहं भवेत् इति। भवन्तं विना अहं जीवितुम् एव न शक्नोमि। धनं कथञ्चित् सम्पादयितुं शक्येत, किन्तु प्राणाः सकृद्गताः चेत् पुनः प्राप्तुं न शक्याः खलु। महता व्ययेन वा अहं भवतः चिकित्सायाः व्यवस्थां करिष्यामि इति सगद्गदम् उक्तवान् सुरेशः। अनन्तरं सः गृहं विक्रीय प्राप्तेन धनेन वैद्यम् आनीय पितामहस्य चिकित्सां कारितवान्। तथापि मासाभ्यन्तरे पितामहः दिवङ्गतः। गृहविक्रयणेन प्राप्तस्य धनस्य कश्चन भागः सुरेशस्य समीपे आसीत्। तत् व्ययीकृत्य पितामहस्य अन्त्यकर्माणि कृतवान् सः। अग्रे किम् इति प्रश्नः इदानीं बाधते स्म सुरेशम्। एकदा सः ग्रामात् बहिः स्थितायाः शिलायाः उपरि उपविश्य स्वस्य धनस्य गणनां कुर्वन् आसीत्। आहत्य 20 रजतनाणकानि अवशिष्टानि आसन्। एतदाधारेण कथं जीवनं करणीयम् इति यावत् सः चिन्तयन् आसीत्, तावता तेन मार्गेण गच्छन् कश्चन व्याधः तत्समीपम् आगत्य तदीयं मुखं क्षणकालं यावत् निर्निमेषं दृष्ट्वा, भवतः मुखस्य दर्शनात् भासते यत् युवराज्ञी परिणययोग्यः अस्ति भवतः इति। मित्र, अलं चिन्तया, उत्तमानि दिनानि दृश्यन्ते भवता इति उक्त्वा सुरेशस्य पुरतः स्थितात् नाणकराशितः एकं नाणकं स्वीकृत्य मौनेन ततः निर्गतवान्। आदिनं व्याधस्य वचनानि एव सुरेशस्य मनसि आवर्तमानानि आसन्। रात्रौ तेन स्वप्ने स्वशिरसि वज्रखचितं किरीटम् अपि दृष्टम्। कुक्कुटरवस्य श्रवणात् तस्य जागरणम् अभवत्। उषः काले दृष्टः स्वप्नः अवश्यं साकारतां गमिष्यति इति पितामहेन उक्तं वचनं स्मृतवान् सुरेशः। एतस्मिन् ग्रामे एव यदि तिष्ठामि तर्हि युवराज्ञ्याः परिणयः असाध्यः इति चिन्तयन् सुरेशः तस्मिन् एव दिने राजधानीं प्रति प्रयाणम् आरब्धवान्। मार्गे आहारादीनां निमित्तं धनव्ययः कृतः आसीत् इत्यतः राजधानीप्राप्तिसमये 3 नाणकानि अवशिष्टानि आसन् सुरेशस्य समीपे। राजधानीं प्राप्य बुभुक्षानिवारणार्थं सः एकम् उपहारमन्दिरं प्रविष्टवान्। तस्य उपहारमन्दिरस्य स्वामिनी पद्मावती। यदा सुरेशः तत् उपहारमन्दिरं प्रविष्टवान् तदा तत्र 10 जनाः भोजने निरताः आसन्। पद्मावती सुरेशतः एकं रजतनाणकं स्वीकृत्य तस्मै अपि भोजनं परिवेशितवती। सुरेशः भोजनम् आरब्धवान्। तत्काले कश्चित् पद्मावतीं पृष्टवान्, भवत्याः मुखे कश्चन आतङ्कः दृश्यते खलु?
गतसन्दर्भे यदा अहम् अत्र आगतः तदा भवती उक्तवती आसीत् यत् राजा अर्बुदरोगेण पीड्यमानः अस्ति इति। किं तस्य रोगः इतोपि न उपशान्तः इति। तदा पद्मावती दीर्घं निश्वस्य प्रतिवेशिराज्यस्य आस्थानवैद्यस्य कृपया राज्ञः अर्बुदरोगः निर्मूलतां गतः। किन्तु मम चिन्ता युवराज्ञ्याः विवाहविषये। सा तदा तदा एकं स्वप्नं पश्यति। स्वप्ने कश्चित् दिवि मन्दिरं गच्छन्ती तां सर्पदंशनात् रक्षति। स्वप्नानुगुणं यः मां सर्पदंशात् रक्षति तम् एव परिणेष्यामि इति वदति सा। अद्यावधि देवीमन्दिरमार्गेण सर्पशिशुः अपि केनापि न दृष्टः। न जाने तस्याः परिणयः कदा भविष्यति इति उक्तवती। एतत् सर्वं श्रुत्वा सुरेशः चिन्तितवान् यत् सौभाग्यवशात् युक्ते एव काले मया राजधानीं प्रति आगतम् अस्ति। भोजनं समाप्य सः आहितुण्डिकस्य अन्वेषणार्थं निर्गतवान्। कुत्रचित् आहितुण्डिकः कश्चन तेन दृष्टः अपि। सः तं पृष्टवान्, निष्कासितदन्ततः कश्चन सर्पः आवश्यकः मम। तादृशः सर्पः अस्ति वा भवत्समीपे इति। कुतो न, रजतनाणकद्वयमितं मूल्यं तस्य इति उक्तवान् आहितुण्डिकः। स्वसमीपे यत् नाणकद्वयम् अवशिष्टम् आसीत् तत् आहितुण्डिकाय दत्त्वा तेन दत्तं सर्पं काण्डोले संस्थाप्य देवीमन्दिरमार्गे कस्यचित् गुल्मस्य पृष्ठतः उपविष्टवान् सुरेशः। गमनागमनकर्तॄन् जागरूकतया पश्यन् स्थितवान् च। सूर्यास्तः जातः। अन्धकारप्रसारः अपि आरब्धः। अत्रान्तरे राजवेषधारिणी काचित् सुन्दरी तरुणी तेन मार्गेण आगता। सुरेशः झटिति उत्थाय सर्पं तस्याः उपरि क्षिप्तवान्। सर्पः तस्याः स्कन्धे पतितः। एतस्मात् दिग्भ्रान्ता सा उच्चैः आक्रोशनं कृतवती। तत्क्षणे एव सुरेशः गुल्मात् बहिः आगत्य उद्लुत्य तस्याः पार्श्वे तिष्ठन् लीलया सर्पम् आकृष्य ततः क्षिप्तवान्। कम्पमानशरीरा सा सुन्दरी क्षणकालस्य अनन्तरम् आहो मम स्वप्नः साकारतां गतः, भवान् एव मम पतिः इति सुरेशम् उक्तवती कटाक्षेण पश्यन्ती। भवत्याः वचनस्य किं तात्पर्यम् इति आश्चर्यमिश्रितस्वरेण पृष्टवान् सुरेशः किमपि अजानन् इव। तदा सा स्वस्य स्वप्नस्य वार्तां निवेद्य यः मां सर्पात् रक्षति सः एव परिणेतव्यः इति मया निर्णयः कृतः अस्ति। यदि भवान् मां न परिणयेत् तर्हि अहम् आजीवनं कन्यारूपेण एव तिष्ठेयम् इति उक्तवती। एतत् श्रुत्वा महता आनन्देन सुरेशः तस्याः हस्तं गृहीतवान्। ततः तौ मन्दिरं गत्वा अर्चकेन दत्तयोः मालयोः परस्परसमर्पणेन पतिपत्न्यौ जातौ। सुरेशस्य हस्तं गृहीत्वा एव सा सुन्दरी पर्वतात् अधः आगतवती। सर्वं स्वप्नम् इव भावयन् सुरेशः ताम् अनुसृतवान्। यदा सा पद्मावत्याः उपहारमन्दिरं प्रविष्टवती तदा वास्तविकप्रपञ्चम् आगतवान् सः। भवती अत्र किमर्थम् आगता? एषा किं ज्ञातपूर्वा भवत्या इति आश्चर्येण पृष्टवान् सुरेशः। तदा सा तरुणी हसन्ती पूर्वं कदाचित् कस्मिंश्चित् रथयात्रावसरे लब्धां माम् एषा पद्मावती एव महता प्रेम्णा पोषितवती। अतः एतस्याः पुत्री अस्मि अहम् इति उक्तवती। एवं तर्हि भवती युवराज्ञी न? इति पुनरपि आश्चर्येण पृष्टवान् सुरेशः। मम नाम एव युवराज्ञी इति
इति उक्तवती सुन्दरी। एवं स्थिते भवत्याः समीपे राजवस्त्राणि कथम् इति पृष्टवान् सुरेशः। तदा युवराज्ञी हसन्ती अहं युवराज्ञ्याः आत्मीयसख्याः सखी अस्मि, अतः युवराज्ञ्याः मम च आत्मीयपरिचयः। तस्याः प्राचीयवस्त्राणि अहं तदा तदा प्राप्नोमि, तेषां धरणे मम विशेषरुचिः इति उक्तवती युवराज्ञी। एतयोः सम्भाषणं पाकशालायां स्थित्वा एव श्रुतवती पद्मावती बहिः आगत्य, वत्से, मम शरीरस्य बलं क्षीयमाणम् अस्ति। मम एतस्य उपहारगृहसाम्राज्यस्य योग्यः उत्तराधिकारी अद्य प्राप्तः अस्ति। इतः परम् एतस्य सर्वस्य अधिपतिः एषः एव इति उक्तवती। भवती सर्वदा वदति स्म खलु, आगतस्य सर्वस्य अपि वरस्य तिरस्कारं करोति भवती। न जाने विवाहयोगः भवत्याः ललाटे लिखितः अस्ति वा न वा इति। अद्य तु भवती सन्तुष्टा स्यात् खलु इति हसन्ती उक्तवती युवराज्ञी। तदा पद्मावती युवराज्ञ्याः कपोलं प्रीत्या ताडयन्ती, मम यावान् सन्तोषः ततोऽपि दशगुणितः सन्तोषः प्राप्तः अस्ति खलु भवत्याः, यतः मनस्साम्राज्यस्य महाराजः एव प्राप्तः अस्ति भवत्या इति उक्तवती। आम्, अहम् अस्मि महाराजः। युवराज्ञ्याः पतिः महाराजः खलु भवेत्। मम स्वप्नः एतेन प्रकारेण साकारतां गतः इति सन्तोषेण हसन् उक्तवान् सुरेशः। कथा समाप्ता।